महाबुद्धिर् महावीर्यो महाशक्तिर् महाद्युतिः अदि अनिर्देश्य वपुश्रीमान् अमेय आत्मा महाद्रिधृत्. महाबुद्धिः, द वाइसेस्ट अमंग द वाइस. महावीर्यः, द मोस्ट पावरफुल वन, बिकॉज इग्नोरेंस विच इज द कॉज ऑफ संसारा इज हिज ग्रेट पावर. महाशक्तिः, वन विद ग्रेट रिसोर्सेज ऑफ स्ट्रेंथ एंड स्किल. महाद्युतिः, one who is intensely brilliant both within and without. Anirdeshya Vapuhu, one who cannot be indicated to another as he is this, because it cannot be objectively known. Shriman, one endowed with greatness of every kind. Ameya Atma, the spirit with intelligence that cannot be measured by anyone. Mahadhridhik, one who helped the great mountain Mandara at the time of churning of the milky ocean, and also Govardhana in his Krishna incarnation. धन्यवाद महोदय. धन्यवाद. एकोनविंशति तमः श्लोकः. महाबुद्धिः, महावीर्यः, महाशक्तिः, महाद्युतिः, अनिर्देश्य वपुः, श्रीमान् अमेयात्मा, महाद्रिधृक्. सो अत्र पश्यन्तु, उपरितनसंस्कृतदेवनागरीलिप्यां धृत् इति अस्ति, अत्र आङ्ग्ललिपि अस्ति के इति, महाद्रिधृक्. उभावपि सम्यक् एव, उभावपि उभयतापि पाठः अस्ति, महाद्रिधृत् धृत् अथवा महाद्रिधृक् अस्ति. प्रथमं नाम अस्ति महाबुद्धिः. महाबुद्धिः, बुद्धिः इति जानीमः, बुद्धिः बुद्धिः इत्युक्ते किम्? महाबुद्धिः, एषः महाबुद्धिमान्, बुद्धिमा बुद्धिमन्तः मानवाः जन्तवः ये सन्ति तेषु एषः अत्यन्तम् अतीव बुद्धिमान्, श्रेष्ठः अस्ति इति महाबुद्धिः. इदानीं बुद्धिः इत्युक्ते किम् इति प्रश्नः. बुद्धिः इति मनः इति एकमस्ति, मनः इति एकम् इन्द्रियम्. अनन्तरं बुद्धिः इत्युक्ते भेदः कः? मनः तथा बुद्धिः अनयोः भेदः कः? बुद्धिः इत्युक्ते इष्टम् अनिष्टम्. मनः इत्युक्ते केवलम् इन्द्रियमस्ति. इन्द्रियस्य द्वारा किं भवति? ग्रहणं भवति, विषयस्य ग्रहणं भवति. परन्तु तत् सः विषयः इष्टः अनिष्टः इति, अथवा उत्तमम् अनुत्तमम्, उत्तमः अथवा अनुत्तमः इति ज्ञानं विवेचनं केन भवति अथवा कया भवति? अथवा बुद्ध्या भवति. बुद्धिः तस्य विवेचनपरत्वं भवति. तत्र एषः श्रेष्ठः महाबुद्धिः इति अत्र अर्थः. अनन्तरं महावीर्यः. वीर्यः, वीर्यम् इति वयं जानीमः, वीर्यम् अस्य पुनः महावीर्यः. वीराः ये सन्ति तेषु एषः महावीरः, अथवा अस्य वीर्यं महत् अस्ति इति महावीर्यः एषः. अत्र पूर्वस्मिन् अग्रिमं नामस्ति महाशक्तिः. महाशक्तिः शक्तिमान् इति, महाशक्तिमान् इति महाशक्तिः, शक्तिः अस्य अतीव अस्ति इति महाशक्तिः. इदानीं शब्दाः त्रयः आगताः. पूर्वस्मिन् श्लोके महाबलः इति आसीत् अन्तिमं नाम, महाबलः इति इत्युक्ते महाबलवान्, बलवान् सर्वेषु बलवत्तमः इति महाबलवान्. इदानीं महावीर्यः, महाशक्तिः. इदानीं बलवीर्यशक्ति अनयोः पुनः भेदः कः? अत्र शक्तिः, वीर्यः, बलः इति, बलः समानं किम्? किञ्चित् भेदः वर्तते अत्र. अतः बलः इत्युक्ते साधारणतः आङ्ग्लभाषायां स्ट्रेङ्थ् इति वक्तुं शक्नुमः. स्ट्रेङ्क्त्, स्ट्रेङ्क्त् पावर् इति भेदः अस्ति. स्ट्रेङ्क्त् पावर् इति यथा शब्दाः सन्ति तत्रापि अर्थभेदः वर्तते एव, तथैव अत्रापि बलम् इत्युक्ते स्ट्रेङ्क्त् इति, उदाहरणार्थं वाक्ये यथा शिशोः बलं रोदनम् इति. शिशोः मीन्स् शिशोः स्ट्रेङ्क्त्, इट् इस् स्ट्रेङ्क्त् एण्ड् वीक्नेस् इति
भवति तथा अस्य बल इत्युक्ते स्ट्रेङ्थ् इति चिन्तयितुं शक्यते. अतः प्रयोगे वस्तुतः किं भवति, तस्य पर्यायत्वेन प्रयोगः भवति कदाचित्, परन्तु साधारणतः सामान्यतः बलमित्युक्ते स्ट्रेङ्थ्, वीर्यम्. अत्र वीर्यम् इत्युक्ते पावर् अथवा विगर् इत्यपि अर्थः भवितुमर्हति. अत्र महावीर्यः, अनन्तरं महाशक्तिः. शक्तिः इत्युक्ते पुनः अत्र सामर्थ्यं, किमपि कर्तुं सामर्थ्यम्, एबिलिटि अस्ति इति शक्तिः. अत्र शक्यम् इत्युक्ते सामर्थ्यम्. अनन्तरं महाद्युतिः, द्युतिः कान्तिः. अस्य महाद्युतिः अस्ति, सर्वे ये कान्तिमान् पदार्थाः, कान्तिमन्तः, कान्तियुक्ताः पदार्थाः ये सन्ति ते महाद्युतिः. कान्तियुक्ताः ये पदार्थाः सन्ति, सूर्यः, चन्द्रः अथवा अग्निः, सर्वे कान्तियुक्ताः पदार्थाः ये सन्ति तेषामपि कान्तिं एष एव ददाति महाद्युतिः. अनन्तरम् अनिर्देश्योपुः अत्र पश्यन्तु, अनिर्देश्य वपुः, निर्देशनं कर्तुं न शक्यम्. वपुः इत्युक्ते देहः, शरीरं, गात्रं. निर्देशं कर्तुम् अस्य देहस्य निर्देशम् अथवा गात्रस्य आकारस्य निर्देशं कर्तुं, निर्देशम् इत्युक्ते विवरणं कर्तुं न शक्यम्. निर्देश्योपुः, अस्य शरीरं तादृशम् अस्ति इति अनिर्देश्योपुः. अतः निर्देशम् इत्युक्ते विवरणं कर्तुं न शक्य. विवरणमित्युक्ते किम्? विवरणमित्युक्ते यथा भगवतः ज्ञानम् अथवा साक्षात्कारं केना कस्यापि भवति, भगवतः साक्षात्कारं भवति ऋषीणाम् अथवा ज्ञानिभ्यः तस्य साक्षात्कारं भवति ज्ञानिभिः. परन्तु यैः साक्षात्कारं क्रियते अथवा अपरोक्षज्ञानं भवति ते अन्येभ्यः तस्य विवरणं दातुं न शक्नुवन्ति. कथमस्ति भगवान्, कथमस्ति तस्य गुणाः कथं सन्ति इति इत्यादिकं विवरणं कर्तुं, साकल्यनिवरणं कर्तुम् अथवा न ज्ञायते, न पारयन्ति, न शक्यं तथा. यथा मया साक्षात्कारं कर्तुम् अहं साक्षात्कारं कर्तुं यदि इच्छामि तदा मयैव साधनं कृत्वा तस्य अनुभवः सम्पादनीयः. अन्यथा मम अनुभवः कथम् अस्ति, अन्येभ्यः तस्य विवरणं दातुं तत्र न शक्यं भवति इति अनिर्देश्योपुः इति एकः अर्थः. अनन्तरं केचन जनाः अत्र भाष्यकराः अत्र पुनः अत्र विभजनं कुर्वन्ति, पदविभजनं कथा अनिर्देश्यः तथा अवपुः. अत्र अकारः आदौ अस्ति अत्र, तत्र तस्य योजनं निर्देश्यपदेन सह अपि कुर्वन्ति, वपुः पदेन सह अपि कुर्वन्ति अनिर्देश्य तथा अवपुः. उदाहरणं यथा अनादिनिधम् इति पूर्वमासीत् कुत्रचित्, अनादिनिधम् अनादिनिधनम् अस्य अर्थः कः भवति कृपया वदतु कोऽपि. अनादिनिधनः इत्युक्ते किम्? अस्य पदार्थ पदस्य अर्थः कथं भवति कोऽपि वक्तुं शक्नोति अत्र भगिनि? अनादि मीन्स् वेरि ओल्ड्, वेरि वेरि ओल्ड्. अनादि आदिः नास्ति, स अनादि आदि आदि अब्सल्यूट् बिगिनिङ्ग्. ओके, अनन्तरं निधन, अनादिनिधन इति अस्ति. के सन्ति अन्ये, के सन्ति अद्य
ना जाना लॉर्ड बेल थना मणि धनम वेल्थ नो हाँ तो धनमिति निधनम परंतु निधनमिति जानीमः निधनम इत्युक्ते किम् निधनम कस्यापि निधनम अभवत् इत्युक्ते किम् सः निधनम् इट्स अ डेथ महोदय हाँ डेथ अंत अंत्यम अंत्यम अभवत् निधनम् इदानीम् अनादि निधनम् इत्युक्ते अनादिः अस्ति इत्युक्ते आदिः नास्ति इति अर्थः तत्तु सम्यक् एव प्रकृतः आदिः नास्ति परन्तु तस्य अन्त्यमस्ति किम् इदानीम् अत्र निधनम् इति उक्तम् अस्ति अन्त्यमपि नास्ति तस्य अनादिः तस्य निधनमपि नास्ति इति वक्तव्यं परन्तु इदानीम् अनादि निधनं निधन इति अत्र समस्तपदमस्ति तस्य अर्थः कः भवति तस्य आदिः नास्ति परन्तु अन्त्यमस्ति इति अर्थः तथा भवेत् परन्तु एवं विभजनं कुर्मश्चेत् अनादि इति विभजनं कृत्वा निधनम् इति विभजनं कुर्मश्चेत् तत् वैपरीत्यं भवति तथार्थ विपरीतार्थः भवति अनिष्टं तथा सा किं भवेत् अकारस्य योजनम् अत्रापि भवति अनादि अपि अनिधनमपि अस्य विभजनं तथा भवति अनादि तथा निधनमिति तत्र पदच्छेदन्म न कर्तव्यम् अनादि तथा अनिधनम् अ इति कामन् फ्याक्टर् मेथमेटिक्स् गणित बीजगणिते भवति ए ए इण्टु बि प्लस् सि भवति खलु इक्वल् टु ए इण्टु बि ए इण्टु सि ए बि प्लस् ए सि भवति सो ए इस् कामन् फ्याक्ट् तथैव अत्र अनादि अनिधनं तत् आदिः अपि नास्ति निधनमपि नास्ति इति अर्थः अत्र तथैव अत्रापि अनिर्देशो भू भाष्यकारैः कृतः विभजनम् अत्र अनिर्देश्यः तत्र अवपुः अनिर्देश इति पुनः तस्य निर्देशनं कर्तुं न शक्यम् इदम् एतत्तेव इति एवमेव अस्ति अस्य गुणः स्वभावः इति निर्देशनं कर्तुं न शक्यम् इति अनिर्देश्यः तथानन्तरम् अवपुः अवपु इति अदेहः तस्य शरीरं परिमित आकारम् एवमेव आकारं निश्चित आकारं नास्ति अथवा अवपनिराकारः अपि इति वदन्ति निराकारः इत्युक्ते किं तस्य प्राकृतदेहः नास्ति इति अवपुः इति तत्र अर्थः अपि कृतः अस्ति अनन्तरं श्रीमान् श्रीः अस्ति अस्य ऐश्वर्यलक्षणा समग्रा श्रीः यस्य सः श्रीमान् इति अर्थः अनन्तरम् अमेयात्मा पुनः अमेयात्मा सर्वैः प्राणिभिः अमेयः मातुं न शक्यः अस्य बुद्धिः अपि अथवा सः एव अस्य सः मातुम् अशक्यः इति अमेयात्मा इति एकः अर्थः पूर्वमपि अमेयात्मा इति आगतमस्ति इदानीं किमुच्यते अत्र श्रीमान् अथवा अनन्त आत्मानः अस्मिन् शरीरे भवन्ति इति अमेय आत्मा अमेय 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 आत्मा आत्मानः अनन्ताः आत्मानः अस्मिन् शरीरे अमेय अत्यन्त अपरिमितात्मानः अस्मिन् शरीरे एव भवन्ति इति अमेय आत्मा इति अन्य अर्थः कर्तुं शक्यते अथवा अनन्तरं केनचित् एवं कृतमस्ति श्रीमान् अमेय आत्मा इति एकं पदम् श्रीमान् अमेयात्म इति पदद्वयमस्ति अत्र परन्तु श्रीमान् एकं पदमेव कथं श्रीमान् श्रीमान् अमेयात्म एवं क्रियते चेत् किं भवति अथवा श्रीमान् श्रीमान् मये आत्मा इति इदानीं किं भवति श्रीमान् अथवा यथा उष्णतामान वायुमान इति वदामः तथा श्रीमान् इति तथा कश्चित् भाषकारः
अर्थः पदच्छेदनं कृतम् ततः श्रीमान् श्रीमान् इत्युक्ते उष्णमान इति वदामः अथवा किलोमीटर् मान भारमान भवति मानम् इत्युक्ते मानदण्डः यथा मान मितिः अस्ति मानदण्डः मापिकाम् इदानीं श्रीः श्रीः का लक्ष्मीः अन्यैः मातुं न शक्यः सः अन्यैः मातुं न शक्यः अन्यैः जीवगणैः अन्ये सर्वे जीवगणाः एव जीवाः एव तैः मातुं न शक्यः एषः इति अमेयात्मा तु अस्ति परन्तु श्रीमान श्री श्रिया दण्डः अथवा मानः मानं यदस्ति इति उदाहरणार्थं अतः सूर्यः कियद्दूरे अस्ति अतः अथवा नक्षत्रं कियद्दूरे अस्ति इति कथं मानं कुर्मः अथवा कथं तस्य मानं भवति किलोमीटर् मध्ये अथवा मैल् मध्ये कुर्वन्तः चेत् बहु दीर्घं भवति तत् बहु बृहत् भवति इति किं भवति लैट् इयर्स् मध्ये मध्ये वयं मातुं तस्य मानं भवति कदाचित् लैट् इयर् अतः तत्र समीपतमं नक्षत्रमस्ति प्रायः अल्पा सेञ्चुरि इति किमपि अस्ति तस्य दूरमस्ति प्रायः एट् आर् संथिङ्ग् एट् लैट् इयर् संथिङ्ग् इदानीं किलोमीटर् मध्ये बहु बहु बृहत् भवति इदानीमपि श्रीमान श्री श्री एव लक्ष्मी एव मानम् अत्र सो लक्ष्मी एव तथैव यथा बहु बृहत् मानं भवति चेत् इदानीं श्री इति चिन्तयामः श्री इत्युक्ते श्री केवलं श्रीः तस्य मानं कर्तुं प्रायः चिन्तयितुं शक्नोति सा तयापि तस्य साकल्येन मानं तस्य सर्वे गुणाः चिन्तयितुं कलयितुं गणयितुं न शक्याः गुणाः तथापि तस्याः मानं सर्वाधिकम् अस्ति श्रियाः मानम् अथवा बुद्धिः सामर्थ्यं सर्वाधिकम् अस्ति इति कृत्वा श्री तस्याः मानम् उपयुज्य किञ्चित् किम् ऊहां कर्तुं शक्नुमः वयम् इति श्रीमानमये आत्मा इति पदच्छेदनं कृतमस्ति श्रीमान मे आत्मा श्रीमान श्रीमानदण्डेन ज्ञातुं प्रयत्नं कर्तुं शक्यः तथापि तत्तु पूर्णतया ताकलेन न शक्यमेव इति अनन्तरम् अन्तिमं पदमस्ति महाद्रिधृक् महाद्रिधृक् अद्रि इत्युक्ते किं पर्वतः अद्रिः तत्र महाद्रि महापर्वतः महापर्वते अत्र पुराणेषु आख्यानानि सन्ति यथा समुद्रमन्थनसमये किम् अभवत् तस्य मन्दरपर्वतस्य उद्धरणम् अकरोत् अनन्तरम् अथवा श्रीकृष्णावतारकाले गोवर्धनपर्वतस्य उद्धरणम् अकरोत् इति महाद्रिधृक् इत्यपि अर्थः अथवा अद्रि अथवा अद्रिशब्दः आदरशब्दात् उत्पन्नः इति चिन्तयित्वा महान् आदरणीयः कः प्राणदेवः अथवा वायुदेवः तं धरति तमपि प्राणं सर्वेषु धरति इति महाधृतक् महान् आदरणीयः प्राणः तं धरति इति महाधृधृक् इत्यपि अर्थः कृतः अस्ति इति एकोनविंशतितमस्य श्लोकस्य भाष्यसङ्ग्रहः नमस्कारः धन्यवादः गुरुजी वाट्स् द मीनिङ्ग् आफ् वपु वपु वपुः देहः शरीरं शरीरम् धृक् मीन्स् धृतवान् अत्र धृत् अथवा धृक् अपि भवति धृ इति धरति इति क्रियापदमस्ति धृक् इति शब्दः वस्तुतः षकारान्तशब्दः अस्ति मूर्धन्यषकारान्तशब्दः तस्य प्रथमाविभक्तिः एकवचनम् अस्ति धृक् धृक् धृषौ धृषः इति धृक्कमिति यः धरति सः धृक्
धन्यवाद धन्यवाद महोदय धन्यवाद महोदय धन्यवाद महोदय।